इंद्रादयः चत्वारः त्वां प्रार्थयन्ते तेषु अन्यतमं वृणीष्व इति। यः यस्यां जातसङ्कल्पः सः तामेव कथं परार्थम् एवं वक्तुम् अर्हति। बलवती खलु भवतामिव मम अपि दमयन्त्याम् इच्छा, तस्मात् न हर्हन्ति भवन्तः एकार्थसमुपेतं मां तत्रैव दूतकर्मणा प्रेषयितुम् इति। मयन्ति तु समीपम् उपसर्पन्तः तम् आलोक्य आकृत्य एव कमपि प्रभाववन्तं पुरुषविशेषम् अवधार्य तत्सम्भावना कृतत्वरा सखीभिः सह ससम्भ्रमं मुक्तासना बभूव। तस्य तेजसा जडीभूतासु इव स्थितासु सखीषु दमयन्ती शनकैः तम् आबभाषे। रूपम् एव आर्यम् अर्हत्तमम् अवगमयति, तथा स्वरूपेणापि अवगन्तुम् उत्कण्ठते मे मनः। किञ्च बलवत् रक्षिते अत्र राजनि उग्रशासने च सत्यपि कथं नु केनापि अलक्षितः प्रविष्टः भवान्। अयि राजपुत्री, नलं नाम नैषधं देवानां दूतकर्मणा त्वाम् उपस्थितं च मां विद्धि। इन्द्र अग्नि यम वरुणाः चत्वारः देवाः त्वां प्रार्थयन्ते। तत्प्रभावेनैव बलवत् गुप्तिमति अपि तव अवरोधे मम अनिरोधः बभूव। ब्रूहि कथमः तेषु ते पतित्वेन रोचते इति। नाथ, यः अयं मम आत्मा यच्च अन्यत् मदीयं वस्तु तत्सर्वम् अंशवाक्यश्रवण समकालमेव त्वत् अधीनं कृतं। मत्प्राप्त्यर्थमेव हि सर्वे अपि अमी राजानः अत्र सन्निपादिताः। तस्मात् त्वत् एकभक्तां मां भजस्व। वैपरीत्ये तु विष अग्न्यादीना आत्मानं त्यक्ष्यामि इति। प्रार्थयमानेषु लोकपालेषु तेषां पादरजसा अपि अतुल्यं मानुषं कथम् इच्छसि। तेषां विप्रियम् आचरन् हि मर्त्यः कथं न मृत्युं मृच्छेत्। तस्मात् त्रायस्व मां देवता अविरोधकृतात् भयात्, वृणीष्व च तेषु अन्यतमम् इति। भो राजन्, आगच्छन्तु भवान् ते देवाश्च स्वयंवरसभां। तत्र तेषां सन्निधौ त्वां वृणे, ततः त्वयि दोषः न स्यात् इति। यदि अंसवाक्येन मया नलः पतिः वृतः, यदि च मनसा वाचा कर्मणा अपि न व्यभिचरामि, तदा लोकवृत्तसाक्षिणः देवाः पुण्यश्लोकं मे पतिं दिशन्तु, गृह्णन्तु च स्वं रूपम् इति। सपदि कृतप्रसादेषु अभौमानि स्वानिलिङ्गानि प्रकाशयत्सु देवेषु सा स्वयम् अस्पन्दिना नेत्रेण अस्वेदिना गात्रेण अमहीस्पृश अङ्घ्रिणा च तान् चतुरः अपि अनिमिषान् तथा तद्विलक्षणेन चक्षुर्निमेषादिलक्षणेन नलं च सम्यक् अवधार्य तान् देवान् प्रणम्य तस्य नैषधस्य कण्ठे वर्णस्रजम् अर्पयामास। देवाः तु तुष्टाः नलाय अष्टौ वरान् ददुः। तत्र शक्रः यज्ञे प्रत्यक्षदर्शनम् अनुत्तमां गतिं च प्रादात्। अग्निस्तु तदिच्छया अग्निसमुद्भवम् आत्मसालोक्यं च दत्तवान्। धर्मराजः पुनः अन्नरसं धर्मे रतिं च अनुगृहीतवान्। वरुणः तावत् तदिच्छया जलोत्पत्तिम् उत्तमां सजं च प्रसादीकृतवान्। एतावता अपि अपरितुष्टाः ते देवाः एका पुत्री एकः पुत्रश्च इति अपत्यद्वयं जायताम् इति सम्भूय एकं वरं दत्त्वा अन्तर्हिताः।